गुजराताय अद्य लभेत विकासपरियोजनानाम् उपायनं। प्रधानमन्त्री 52,सहस्रकोट्यधिकराशेः विकासपरियोजनानां कुर्यात् उद्घाटनं शिलान्यासं च। प्रधानमंत्री राजकोट, भटिंडा, रायबरेली, कल्याणी, मंगलागिरिसु एम्स इत्याख्यान् चिकित्सालयान् राष्ट्राय समर्पयेत्। भारतस्य बृहत्तमदैर्घ्यसमन्वितस्य केबल सेतोः अपि कुर्यात् लोकार्पणम्। सहैव द्वारकाधीश मन्दिरे अपि कुर्यात् प्रधानमन्त्री पूजार्चनम्। प्रधानमंत्री मोदी अद्य आकाशवाणी माध्यमेन प्रातः 11:15 मन की बात कार्यक्रमेण जनैः सह स्वमनोगतान् संविभाजयेत्। आकाशवाणी दूरदर्शनयोः समस्तवाहिनीभिः एतस्य स्यात् यथापूर्वं प्रसारणम्। गृहमंत्री अमित शाहः अद्य मध्यप्रदेशे निर्वाचनपराः सज्जताः निरीक्षेत। लोकसभासन्दानां प्रबन्धनसमितीनाम् उपवेशने कार्यकर्तॄन् सम्मिल्य असौ साधयेत् संवादम्। संयुक्त राज्य अमेरिका ब्रिटेन देशाभ्यां युद्धविमानैः यमन देशे हुती इत्येतस्य 18 स्थानेषु विहितम् आक्रमणम्। आक्रमणानां प्रयोजनं हुती इत्येतस्य क्षमता निर्मूलनम् इति। रशिया यूक्रेन युद्धस्य 2 वर्षपूरणे सति राष्ट्रपतिः जेलेन्स्की उक्तवान् यत् रशिया देशः अस्माकं स्वप्नान् न ध्वंसयितुं शक्नोति। एतन्मध्ये रशिया देशेन यूक्रेन देशस्य विभिन्न नगरेषु पुनः कृतम् आक्रमणम्। तत्रैव यूक्रेन पक्षतः सञ्जाताक्रमणेषु प्रायः निष्प्रभावितानि आक्रमणानि। अथ क्रीडावार्तासु भारत इंग्लैंड दलयोः मध्ये रांची प्राङ्गणे क्रीड्यमानायां चतुर्थनिकषस्पर्धायाम् अद्य तृतीयदिवसः क्रीडिष्यते। द्वितीयदिवससमाप्तौ भारतेन इंग्लैंड दलं विरुध्य 7 क्रीडकानां हानिपुरस्सरम् 19-200 धावनाङ्काः समर्जिताः। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य गुजरातस्य राजकोट यात्राक्रमे 100,000 सहस्राधिकराशेः अनेकासां बहुविकासपरियोजनानां शुभारम्भं शिलान्यासं च कुर्यात्। सहैव असौ स्वास्थ्यसौविध्यं सुदृढं कर्तुं 5 एम्स इत्याख्यान् चिकित्सालयान् अपि राष्ट्राय समर्पयेत्। इतः अतिरिक्तं प्रधानमंत्री अन्यासामपि मूलभूतपरियोजनानाम् उद्घाटनम् अथ आधारशिलाम् अपि राष्ट्राय अभ्यर्पयेत्। अद्य प्रधानमंत्री नरेंद्र मोदी गुजराते निर्मितस्य ओखा बेट इति स्थलद्वयसंयोजकस्य सिग्नेचर ब्रिज सुदर्शन सेतुं समुद्घाटयेत्। एष सेतुः देशस्य बृहत्तमेषु सिग्नेचर ब्रिज इत्येतेषु सेतुषु अन्यतमः अस्ति। अथ समुद्रे च सिद्धः अपि। नवनिर्मितः सेतुः एषः बेट द्वारकाधीश मन्दिरं प्रतिगन्तृभ्यः श्रद्धालुभ्यः स्थानीयनिवासिभ्यः च अतिसुगमत्वम् आनयेत्। जलमार्गमाध्यमेन या यात्रा होरासु क्रियते स्म सा अधुना होराभ्यन्तरे एव सम्पत्स्यते। प्रधानमन्त्रिणः नरेंद्र मोदिनः आगमनम् उद्दिश्य तदीयदूरगामी प्रभावं च आलक्ष्य सुदर्शनसेतोः अतीव माहात्म्यमस्ति इति। द्वारका इत्यत्र प्रधानमंत्री सहस्राधिककोटिराशिसमन्वितानां परियोजनानां शुभारम्भं लोकार्पणं च कुर्यात्। प्रधानमंत्री बेट द्वारका इत्यत्र पूजामपि अनुष्ठीयात्। पूजनतत्परः समुदायः तु सम्प्रति विशेषतः प्रधानमन्त्रिणं प्रतीक्षते। प्रधानमन्त्रिणः द्वारकागमनम् आधृत्य अत्रत्य जनेषु महान् उत्साहः दरीदृश्यते। 25 फरवरी के दिन भारत देश के यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी जो भेट द्वारका यात्रा के दौरे पर है और भारत देश के प्रथम प्रधानमंत्री है कि जो यह भेट द्वारका भगवान द्वारकाधीश का दर्शन के लिए पधार रहे हैं। तो हमारे यहाँ के भेट द्वारका मंदिर के पुजारी परिवार की ओर से उनका एक हार्दिक स्वागत है। और आज हमारी नज़र से हम देखने जा रहे हैं तो माननीय प्रधानमंत्री श्री और भगवान द्वारकाधीश जी का जो यहाँ दर्शन करके आशीर्वाद प्राप्त करेंगे। और ये हमारे बहुत ही सौभाग्य की बात है कि हमारी जो ये पीढ़ी है, जो ये सुदर्शन ब्रिज है, सब देख के यहाँ के लोग में काफी खुशी का माहौल है।
प्रधानमंत्री नरेंद्र मोदी छत्तीसगढ़े 35,000,000,000 विकासपरियोजनानां शुभारम्भं शिलान्यासं च ह्यः कृतवान्। सः विकसितं भारतं विकसितं छत्तीसगढम् इत्यभिधे कार्यक्रमे अन्तर्जालमाध्यमेन संयुज्य परियोजनाः उपायनीकृतवान्, याः मार्ग रेल यानाङ्गार विद्युत् सौरोर्जासदृशैः महत्त्वपूर्णक्षेत्रैः सम्बद्धाः आसन्। प्रधानमंत्री रायगढ़े एनटीपीसी इत्येतस्य 1600 मेगावाट् परिमितस्य लारा सुपर थर्मल पावर स्टेशन इत्येतस्य विद्युत् संस्थात्रस्य प्रथमं चरणं राष्ट्राय अभ्यर्पितवान्। अथ एतस्यैव 1600 मेगावाट् परिमितस्य द्वितीयचरणस्य आधारशिलाम् अपि असौ स्थापितवान्। वस्तुतः अनेक राज्यकेन्द्रशासितप्रदेशेषु विद्युद्व्यवस्थां भद्रां विधातुम् एष बृहन् प्रकल्पः अस्ति। प्रधानमंत्री साउथ ईस्टर्न कोलफील्ड्स लिमिटेड इत्येतस्य तिसृणां फर्स्ट माइल कनेक्टिविटी इत्यासां प्रमुखपरियोजनानाम् अपि उद्घाटनं कृतवान्, येन अंगाराणां तीव्रतरे पर्यावरणानुकूलिते कुशलयन्त्रीकृते च निकासे सहयोगः वप्स्यते। प्रधानमंत्री स्वसंबोधने छत्तीसगढ़ प्रशासनस्य कार्याणां चर्चां कृतवान्। सः उक्तवान् यत् एतेन प्रशासनेन निर्वाचनकाले प्रदत्तवचनप्रतिबद्धता गम्भीरतया प्रवर्तिता इति। प्रधानमंत्री उक्तवान् यत् विकसित छत्तीसगढ़स्य निर्माणं निर्धनकृषक युवक नारी शक्तीनां प्रवर्धनेन एव सम्पत्स्यते। तेन उक्तं यत् 14,2000 प्राग् यत् धनं लुण्ठ्यते स्म, अद्य तदेव निर्धनानां कल्याणाय प्रयुज्यते इति। 2014 में मोदी ने गारंटी दी थी कि सरकार ऐसी होगी कि पूरी दुनिया में हर भारतीय का माथा गर्व से ऊंचा होगा। ये गारंटी पूरी करने के लिए मैंने अपने आप को खपा दिया। 2014 में मोदी ने गारंटी दी थी कि सरकार गरीबों के लिए कोई कोर कसर बाकी नहीं रखेगी। गरीबों को लूटने वालों को गरीबों का पैसा लौटाना पड़ेगा। आज देखिए, गरीबों का पैसा लूटने वालों पर सख्त कार्रवाई हो रही है। गरीबों का जो पैसा लूटने से बचा है, वही पैसा गरीब कल्याण की योजनाओं में काम आ रहा है। प्रधानमंत्री नरेंद्र मोदी ह्यः सहकारी क्षेत्रे विश्वस्य बृहत्तमान्नभण्डारणयोजनायाः शुभारम्भं कृतवान्। नवदिल्ल्याः भारतमण्डपे सञ्जात समारोहे सः सहकारी क्षेत्रसम्बद्धानाम् अन्यासामपि बृहत्परियोजनानां शुभारम्भं शिलान्यासं च कृतवान्। 11 राज्यानाम् 11 प्राथमिककृषिऋणसमितिभिः सञ्चालितसहकारी क्षेत्रे विश्वस्य बृहत्तमान्नभण्डारणयोजना महत्त्वाधायिचरणं मन्यते। प्रधानमंत्री 500 अन्यप्राथमिककृषिऋणसमितिषु कृषिभण्डारणेन च सम्बद्धसुविधानिर्माणानाम् अपि शिलान्यासं कृतवान्। प्रधानमंत्री देशे 18,000 प्राथमिककृषिऋणसमितीनां सङ्गणकीकरणस्य शुभारम्भं कृतवान्। एषः पदक्षेपः केन्द्रप्रशासनस्य सहकारेण समृद्ध्याः लक्ष्यानुरूपत्वं भजते। एतेन न केवलम् आसां समितीनां कार्यक्षमता वर्धिष्यते, प्रत्युत लघूनां सीमान्तप्रदेशवासीनां च कृषकाणाम् अपि बृहत्स्तरे लाभः भविष्यति। एतस्मिन् अवसरे स्वसंबोधने तावत् प्रधानमंत्री उक्तवान् यत् विगतप्रशासनेन एतस्मिन् पक्षे न अधिकम् अवधानं प्रदत्तम्। प्रधानमन्त्रिणा उक्तं यत् अधुना एतस्मिन् क्षेत्रे विश्वस्य बृहत्तमयोजनारम्भत्वात् भव्यस्तरे हि कृषकाः लाभान्विताः भवेयुः इति। उत्तराखण्ड प्रशासनात् परम् अधुना असम प्रशासनमपि राज्ये समाननागरिकसंहितायाः प्रवर्तनदिशि वर्धते। असम प्रशासनेन 35-उत्तरैकोनविंशतिशततमः असम मुस्लिम विवाह तदुच्छेद पञ्जीकरणविधिः निरस्तीकृतः अस्ति। एष निर्णयः तत्रत्य मुख्यमन्त्रिणः अध्यक्षतायां सञ्जातमन्त्रिमण्डलस्य उपवेशने गृहीतः जातः। राज्ये इदानीं समस्तविवाहाः तदुच्छेदाः च अधिविशेष विवाहाधिनियमानुसारेण करिष्यन्ते। हेमंत बिस्वा शर्मा इत्यसौ उक्तवान् यत् प्रकल्पः एषः बालविवाह समापनाय अस्ति, येन 21 वर्षतः अल्पवर्षीयाणां पुरुषाणां 18 वर्षतः अल्पवर्षीयाणां महिलानां च विवाहः जायमानः अस्ति। एतस्य विधेः समाप्तौ मुस्लिम विवाह पञ्जीकरणमपि विशेषाधिनियमस्य अन्तर्गतं जनपदायुक्तादिभिः कर्तुं शक्यते।
असमप्रशासनेन एतस्य निरसनाय तर्कः प्रदत्तः यत् एष विधिः आङ्ग्लशासनकालिकः आसीत् इति। तमिलनाडुराज्यतः वारत्रयं विधायकपदं बिभ्राणा एस् विजयाधरणी भाजपा इत्यत्र सम्मिलिता जाता अस्ति। ह्यः तमिलनाडुराज्यसम्बद्धेन कांग्रेसदलेन तदा आघातस्थितिः अनुभूता यदा बिलावनकोडक्षेत्रस्य कांग्रेसविधायकपदे समासीना विजयाधरणी दलमेतत् त्यक्त्वा भाजपा इत्यत्र प्रविष्टवती। गतदिवसेभ्यः तावत् तदीयविषये निरन्तरम् एवंविधं अनुमानं प्रकटीयमानमेव आसीत्। तस्याः कांग्रेस् इत्यतः गमनस्य मुख्यकारणं दलान्तर्वर्ती मतभेदः हि प्रोच्यते। ह्यः विजयाधरण्या नवदिल्ल्यां केन्द्रीयराज्यमन्त्रिणः एल् मुरुगन् इत्यस्य अथ भाजपादलीय तमिलनाडुप्रभारीपदासीनस्य अरविन्द मेनन् इत्यस्य च उपस्थित्यां भाजपादलीयां सदस्यताम् अवाप्तवती। लोकसभा निर्वाचनात् पूर्वम् आम आदमी पार्टी अथ कांग्रेस इत्येते हि दले अन्ततः दिल्ली, गुजरात, हरियाणा, गोवा राज्येषु चण्डीगढ़ प्रदेशे च सम्मिल्य निर्वाचनसङ्गरे अवतरिष्यतः। अवधेयास्पदम् एतत् यत् पञ्जाबराज्ये दलद्वयं पृथक् पृथक् एव निर्वाचनसङ्गरे स्पर्धिष्येते इति। दिल्ल्याः 7 आसनेषु तु आम आदमी पार्टी इति दलं 4 स्थानेषु, कांग्रेसदलं च 3 आसनेषु निर्वाचनक्रमे प्रतिस्पर्धिष्येते। कांग्रेसदलीयः नेता मुकुल वासनिकेन उक्तवान् यत् गुजरात राज्ये कांग्रेसदलं 24 आसनेषु आम आदमी पार्टी इति लोकसभायाः भरूच भावनगर रूपयोः आसनयोः निर्वाचनमालक्ष्य स्पर्धिष्येते। प्रियदर्शकाः, वयं संस्कृतानुरागिणः सर्वान् स्मारयामः यत् वार्तावल्याः पुनः प्रसारणम् अद्य भवन्तः यथा निर्धारितसमयं नाम प्रातः 7:30 द्रष्टुमर्हन्ति इति। कल्की धाम मन्दिरं सम्भल जनपदस्य एचोडा कम्भोह इत्यत्र निर्मीयमाणमस्ति। अनतिचिरम् एव एतस्य मन्दिरस्य शिलान्यासम् अकरोत् प्रधानमन्त्री नरेंद्र मोदी। योगानंद जी ने भगवत गीता पर भी बहुत ही अनोखा एक टीका टिप्पणी उन्होंने की है, जो कि क्रिया योग विज्ञान पर आधारित है। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।